राक्षसी तर्जनम् चतुर्विंशः सर्गः। ततस्सीतां समस्तास्तां राक्षस्यो विकृताननाः परुषं परुषा नार्य ऊचुस्तां वाक्यमप्रियम्। किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे आहारशयनोपेते न वासमनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्याहारमनोरामा न त्वं जातु भविष्यसि। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसंगम्य विहरस्व सुखं। मानुषी मानुषं तं तु राममिच्छसि शोभने राज्याद्भ्रष्टमसिद्धार्थं विक्लवं त्वमनिन्दिते। राक्षसीनां वचः श्रुत्वा सीता पद्मनिरेक्षणा नेत्राभ्यामश्रुपूर्णाभ्याम् इदं वचनमब्रवीत्। यदिदं लोकविद्विष्टम् उदाहरथ सङ्गताः नैतन्मनसि वाक्यं किल्बिषं प्रतिभाति वः। न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वा न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा चक्रं समनुतिष्ठति अरुन्धति वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथा अगस्त्यं सुकन्या च्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमी पतिमनुव्रता तथाहमिक्ष्वाकुवरं रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः भत्सयन्ति स्म परुषैर्वाक्यैरावनचोदिताः। अवलीनस्य निर्वाक्यो हनुमान् सिंशुपाद्रुमे सीतां संतर्जयन्ति स्तां राक्षसीरशृणोत्कपिः तामभिक्रम्य संक्रुद्धा वेपमानं समन्ततः वृषं संलिलिहुर्दीप्तान् प्रलम्भान् दशनच्छदान् ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान्। ज्ञेयमर्हति भर्तारं रावणं राक्षसाधिपं संवत्स्यमाना भीमाभिः राक्षसीभिर्वरानना सा बाष्पमुपमार्जन्ति शिंशुपां तामुपागमत ततस्तां शिंशुपां सीतां राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनां वरधारिणीं वत्सयाञ्चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्नतोदरी सीते पर्याप्तमेतावद् भर्तुः स्नेहो निदर्शितः सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रं ते मानुषस्ते कृतो विधिः ममापि तु वचः पत्यं ब्रुवन्त्या कुरु मैथिली। रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकानामीश्वरी भव। अग्ने स्वाहा यथा देवी सचिवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेन गतायुषा। एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वा त्वं भक्षयिष्यामहे वयम्। अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता वाक्यं मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली न च न कुरुषे वाक्यं हितं कालः पुरःसरम् आनीतासि समुद्रस्य पारमन्यर्दुरासदम् रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली
अलमश्रुप्रपातेन त्यज शोकमनर्तकम् भज प्रीतिं प्रहर्षं च त्यजैताम् नित्यदैन्यतां सीते राक्षसराजेन सह क्रीडा यथा सुखम् जानासि यथा भीरु स्त्रीणां यौवनं मद्रुवम् यावन्न ते व्यतिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वम् अधिरेक्षणे स्त्रीसहस्राणि ते सप्तवशेस्तास्यन्ति सुन्दरि उत्पाट्य वा ते हृदयं भक्षयिष्यामि मैथिलि यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्छूलमिदं वचनमब्रवीत् इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोदरां रावणेन हृदां दृष्ट्वा दौहृदो मे महानभूत् यकृत् क्लीहमतोत्पीडं हृदयं च सबन्धनम् आन्त्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्तु प्रगसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्य नृशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतेतिह नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्येमां ततः सर्वाः समान् कुरुत पिण्डकान् विभजाम ततः सर्वा विवादो मे न रोचते तेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं हि तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मांसमास्वाद्य धृत्यामोहतनिकुम्भिलाम् एवं सम्बत्स्यमाना सा सीता सुरसुतोपमा राक्षसीभिर्विरूपाभिर्धैर्यमुत्सृज्य चारुदत्त इति श्रीमद् रामायणे सुन्दरकाण्डे 24 सर्गः।